दास्यन्ते यज्ञभाविताः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यो भुङ्क्ते स्तेन एव सः इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्द दायैभ्यो यो भुङ्क्ते स्तेन एव सः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्ते स्तेन एव सः इष्टान् भोगान्हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत् दायभ्यो यो भुङ्क्ते स्तेन एव सः इष्टान् भोगान्हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायिभ्यो यो भुङ्क्ते स्तेन एव सः ಆರ್ ವೆರಿಗದ ಸಾಧನೆಯಿಂದ ತೃಪ್ತರಾದ ದೇವತೆಗಳು ನಿಮಗೆ ಜೀವನದ ಎಲ್ಲ ಅಪೇಕ್ಷಿತ ಅವಶ್ಯಕತೆಗಳನ್ನು ನೀಡುತ್ತಾರೆ ಆದರೆ ಪ್ರತಿಯಾಗಿ ಕಾಣಿಕೆಗಳನ್ನು ನೀಡದೆ ಕೊಟ್ಟದ್ದನ್ನು ಆನಂದಿಸುವವರು ನಿಜವಾಗಿಯೂ ಕಳ್ಳರು ಶಿಷ್ಟ

पचन्ति पचन्ति आत्म आत्म कारणात कारणात यज्ञशिष्टाशिनः संतो यज्ञशिष्टाशिनः संतो मुच्यन्ते सर्वकिल्बिषैः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघम् पापा भुञ्जते ते त्वघम् पाप ये पचन्त्यात्मकारणात् ये पचन्त्यात्मकारणात् यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्भिषैः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल् विषैः भुञ्जते ते त्वघम् पाप ये पचन्त्यात्मकारणात् भुञ्जते ते त्वघम् पापा ये पचन्त्यात्मकारणात् यज्ञशिष्टाशिनः सन्तो मुच्यन्ते भुञ्जते ते पापा ये पचन्त्यात्मकारणात् यज्ञशिष्टाशिनः सन्तो मुच्यन्ते పాప ద మైండెడ్ ఈట్ ఈట్ ఫుడ్ ఫుడ్ దట్ ఇస్ ఫస్ట్ ఆఫర్డ్ ఇన్ ఆర్ ఫ్రమ్ ఆల్ కైండ్స్ ఆఫ్ అదర్స్ కుక్ ఫర్ దేర్ ఓన్ ఎంజాయ్మెంట్ ఓన్లీ యాగదల్లి మొదలు అర్పించిన ఆహారేవ్ ಆಧ್ಯಾತ್ಮಿಕ ಮನಸ್ಸಿನವರು ಎಲ್ಲ ರೀತಿಯ ಪಾಪಗಳಿಂದ ಬಿಡುಗಡೆ ಹೊಂದುತ್ತಾರೆ ಇತರರು ತಮ್ಮ ಸಂತೋಷಕ್ಕಾಗಿ ಆಹಾರವನ್ನು ಬೇಯಿಸುತ್ತಾರೆ ನಿಜವಾಗಿಯೂ ಪಾಪವನ್ನು ಮಾತ್ರ ತಿನ್ನುತ್ತಾರೆ अन्नात अन्नात भवन्ति भवन्ति भूतानि भूतानि परजन्यात परजन्यात अन्न अन्न समभवाहा समभवाहा यज्ञात यज्ञात भवति भवति परजन्या हा परजन्या हा कर्म कर्म समुद्भवः समुद्भवः भवन्ति भूतानि भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद् भवति यज्ञाद्भवति पर्जन्यो यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः यज्ञकर्म समुद्भवः अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः अन्नाद्भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः अन्नाद्भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भव अन्नाद्भवन्ति भूतानि पर्जन्यादन्न संभव यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भव All living beings subsist on food. ಎಲ್ಲ ಜೀವಿಗಳು ಆಹಾರದಿಂದ ಬದುಕುತ್ತವೆ ಮತ್ತು ಆಹಾರವು ಮಳೆಯಿಂದ ಉತ್ಪತ್ತಿಯಾಗುತ್ತದೆ ಯಜ್ಞದ ಸಾಧನೆಯಿಂದ ಮಳೆ ಬರುತ್ತದೆ ಮತ್ತು ನಿಗದಿತ ಕರ್ತವ್ಯಗಳ ನಿರ್ವಹಣೆಯಿಂದ ಯಾಗವೂ ಉತ್ಪತ್ತಿಯಾಗುತ್ತದೆ